सुरभारती समुपासकाः संस्कृतानुरागिणः प्रियाः श्रोतारः नमस्कारः। संस्कृत साप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनञ्च। अहमस्मि कार्यक्रमस्य उद्घोषकः पुनीत त्रिपाठी। उपस्थितः अस्मि नूतनम् अङ्कम् आदाय। आगच्छन्तु सर्वप्रथमं शृण्मः ललित मोहन तिवारी इत्यनेन प्रस्तुतम् अद्यतनं सुभाषितम्। विद्यानां नरस्य रूपम् अधिकं प्रच्छन्न गुप्तं धनं विद्या भोगकरी यशा सुखकरी विद्या गुरूणां गुरु विद्या बन्धुजनो विदेश गमने विद्या परा देवता विद्या राजसु पूज्यते नहि धनं विद्या विहीना पशु। प्रिय मित्राणि, अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र सुमधुरस्वरेण गायति अस्मदीयः सहयोगी गणेश हेगडे। ॐ या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। अयि सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विक वृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थितास्ति अस्मदीया सहयोगिनी साधना शर्मा। प्रधानमन्त्रिणा नरेन्द्र मोदिना बिहार प्रदेशे महिला रोजगार योजना प्रारब्धा। तेन पूर्व प्रधानमन्त्रिणः डॉक्टर मनमोहन सिंहस्य जयन्त्यां श्रद्धाञ्जलिः अर्पितः। असौ रूसस्य उपप्रधानमन्त्रिणा सह मेलनम् अकरोत्। तेन राजस्थानस्य बांसवाडायां विकास परियोजनानां लोकार्पणं शिलान्यासश्च कृतः। नवरात्रस्य शुभकामनाश्च प्रदत्ताः। राष्ट्रपतिः द्रौपदी मुर्मुः राष्ट्रिय भूविज्ञान पुरस्कारं राष्ट्रिय चलचित्र पुरस्कारं च प्रदत्तवती। वृन्दावने पूजार्चनां कृतवती। एक पेड़ मां के नाम इत्यभियाने दिशां च दर्शितवती। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः आत्माराम सनातन धर्म कॉलेज इत्यत्र स्वच्छता ही सेवा अभियाने श्रमदानम् अकरोत्। अस्मात् सप्ताहात् वस्तु सेवाकरे शैथिल्यं प्रारब्धम्। अयि संस्कृत सेवारताः प्रियाः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थितः अस्मि। अहं ज्ञान विज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारम् आदाय। अस्माभिः साकं संवादाय उपस्थितोऽस्ति अस्माकं सहयोगिना युवराज भट्टराई वर्येण सह विशिष्टातिथिः डॉक्टर चेतन वेदिया वर्यः, संस्कृत प्रवक्ता, दिल्ली सर्वकारः। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चयमेव लाभान्विताः भविष्यन्ति। नमो नमः मित्राणि, अद्य अस्माकं संस्कृत साप्ताहिकी कार्यक्रमे विशेष अतिथिरूपेण आसीनो वर्तते संस्कृत विद्वान्, शोधकर्ता, कविः, संस्कृत सेवकश्च डॉक्टर चेतन वेदियावर्यः। डॉक्टर वेदियावर्यः न केवलम् अध्यापकः, प्रत्युत शोधकर्ता, लेखकः, कविश्चापि वर्तते। मान्य महोदय, स्वागतम् अस्त्यत्र भवतः संस्कृत साप्ताहिकी कार्यक्रमे। नमो नमः युवराज महोदय, नितरां प्रीतोऽस्मि भवता डॉक्टर युवराजेन सह समस्ताय संस्कृत साप्ताहिकी दलाय मम प्रणामाः। मान्य महोदय, सर्वादौ वयं ज्ञातुमिच्छामः यत् भवतः शिक्षा दीक्षा कथम् अभवत्, कथं संस्कृत भाषायां प्रगाढः रागः समुत्पन्नः, कृपया प्रोच्यताम्। युवराज महोदय, प्रभु कृपया मम जन्म जयपुरस्थे वैदिक परिवारे अभवत्।
मम पूर्वजाः ये आसन् ते शुक्लयजुर्वेदस्य शाखाध्यायिनः ब्राह्मणाः सन्तिष्ठन्ति। अतः जन्मादेव गृहे वैदिकऋचानां पठनं पाठनं प्रचलति। अहं सगर्वं वक्तुं पारयामि यत् मम गृहम् एकम् अनौपचारिकं वेदाध्ययनकेन्द्रमस्ति, यत्र निरन्तरं वेदाभ्यासः प्रचलति। एतस्मात् कारणात् एव संस्कृतं प्रति मम रुचिः स्वाभाविकी वर्तते। यथा भवान् वेत्ति यत् कस्यापि जनस्य व्यक्तित्वस्य निर्माणे तस्य पारिवारिक भूमिका अतीव विशिष्यते, तथैव जयपुरे मम गृहस्य पार्श्वे एव अतिप्राचीनः सुप्रख्यातः महाराज संस्कृत महाविद्यालयः अस्ति। एवं देशस्य महान्तो महान्तः संस्कृतज्ञाः यथा श्रीमण्डन मिश्रवर्याः, पट्टाभिरामशास्त्रीवर्याः, चन्द्रधर शर्मा गुलेरी महोदयाः, वैदिक सम्राट रामकिशोर वेदिया, महामहोपाध्याय गिरधर शर्मा चतुर्वेदी इत्यादयः प्रसिद्धाः तेन महाविद्यालयेन सम्बद्धाः सन्ति। तत्रत्य आचार्यं कृत्वा राष्ट्रीय संस्कृत संस्थानस्य भोपाल परिसरात् शिक्षाशास्त्री एवञ्च श्रीमन् लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठात् शिक्षाचार्यम् एवञ्च विद्यावारिधि उपाधिं मम उपगतम्। अस्तु महोदय, भवता तत्र सम्पर्कः भूरि विद्वद्भिः साकं विहितः। अध्ययनकाले एव अतीव तत्र शिक्षा दीक्षा भवतां सुष्ठु समपद्यत। सम्प्रति मान्यवर NCERT, SCERT, इग्नू चेति संस्थासु पाठ्यक्रमनिर्माणे शैक्षिक सामग्री लेखने च भवतः योगदानं प्रशंसार्हम् इति तु विदितमेव। अतः अहं ज्ञातुमीहे यत् एतेषु कार्येषु को वा विशेषः प्रवर्तते। सम्प्रति तासु संस्थासु कृपया प्रोच्यताम्। सत्यम् आह भवान्। यथा वयं जानीम यत् NCERT, SCERT इति संस्थाद्वयस्य शिक्षक प्रशिक्षणे शैक्षणिक अनुसन्धाने च महती भूमिका वर्तते। विगतः 15 वर्षैः अहं शिक्षक प्रशिक्षण कार्यशालायां सक्रियां भूमिकां निर्वहामि। एवं इग्नू इति विश्वविद्यालये संस्कृते स्नातकोत्तर पाठ्यक्रमे पाठाः इकाईरूपेण मया लिखिताः सन्ति। एवं यतोहि ज्योतिषशास्त्रे अहं लब्धसुवर्णपदकोऽस्मि एवञ्च विषयेऽस्मिन् मम विषयज्ञता वर्तते। अतः तत्रत्य निदेशिका महोदयायाः आग्रहः आसीत् यत् ज्योतिर्विज्ञानसम्बन्धी इकाईनां लेखनं कर्तव्यम्। ममापि आग्रहम् आसीत् यत् सरलं सहजरीत्या संस्कृतभाषायां निहितं वैज्ञानिकपक्षाणाम् अन्तर्वस्तुपरक उपागमस्य अन्तर्गतम् उपस्थापनम्। अस्तु, तत्र भवद्भिः उपस्थापितम्। आम्, एवं प्रभुप्रसादेन अहं साफल्यम् उपगतम्। एवं सुष्ठु महोदय, तत्र ज्योतिषशास्त्रस्य गणितविज्ञानम् उपस्थापितं भवति। आम्, तत्र गणितविज्ञाने ये तथ्याः सन्ति येषां माध्यमेन वयं गोल, ग्रह, गति, वक्र इत्यादयः येषां वैज्ञानिक कथं तेषां व्याख्यां भवितुमर्हति इत्यस्मिन् विषये अवधेयम्। सुष्ठु। अस्तु वेदियावर्य, भवद्भिः तत्र पाठ्यक्रमलेखने शैक्षिक सामग्री लेखने नैजं योगदानमत्र प्रतिपादितं। सम्प्रति अहं प्रष्टुं वाञ्छामि यत् विद्यालयीयस्तरेपि भवता कार्यं क्रियते, तर्हि तत्र प्रश्नपत्रनिर्माणे मूल्याङ्कनप्रक्रियायां च भवतः अनुभवः कः अस्ति? तत्र खलु कीदृशं भवता नूतनता प्रवर्तनं विहितम् उत वा विधीयते? तद्विषये किञ्चित् प्रतिपाद्यताम्, यतोहि अस्माकं श्रोतारः छात्राः अपि सन्ति। अस्तु, युवराजवर्यः अतीव समीचीनोऽयं प्रश्नः उपस्थापितः भवता। यत् कोऽपि शिक्षकः कक्षागतपरिस्थितिषु शिक्षणस्य क्रियान्वयनं करोति, सत्यं यत् तेषां छात्राणां कृते समुचित अधिगमस्य अवाप्तिः स्यात्। परम् आत्मनः अनुष्ठानेऽस्मिन् स कियत् सफलोऽभूत् एतस्य तथ्यस्य ज्ञानं स मूल्याङ्कनेनैव प्राप्नोति। एवं शैक्षिक मूल्याङ्कनम् एकां जटिलाम् एवञ्च मनोवैज्ञानिकी प्रक्रिया वर्तते। वैदिक कालादेव गुरवः शिष्याणां समुचित मनोवैज्ञानिक मूल्याङ्कनाय कुर्वन्तः सन्ति। एवं ज्योतिषशास्त्रस्य मुहूर्तचिन्तामणौ एकं सुपुष्कलं मूल्याङ्कन सम्बन्धी उदाहरणं मया स्मर्यते। एवं उक्तञ्च तस्मिन् काले स्थापयेतत् पुरस्तात्
वस्त्रं शस्त्रं पुस्तकं लेखनीं च स्वर्णं रौप्यं यच्च गृह्णाति बाल स्थैराजीवस्तस्य वृत्तिप्रदिष्ठा। एवं सम्प्रति नवीनशिक्षानीतौ अपि दक्षता आधारित मूल्याङ्कनोपरि बलं दत्तमस्ति। अनेन छात्राणाम् अन्तर्निहितक्षमतानां समुचितनिर्धारणम् एवञ्च तेषां भविष्यस्य विषये प्रागुक्ति कर्तुं शक्यते। एवं तर्हि तत्र दक्षताधारित मूल्याङ्कनविषये विशेषतः कार्यं विधीयते। आम्, सम्प्रति दक्षता आधारित मूल्याङ्कनोपरि विशेषं बल प्रदीयमानो अस्ति। अस्तु चेतन महोदय, दिल्ली राजधानी खलु भवतः कार्यक्षेत्रम्, अतः पृच्छामि यत् दिल्ल्यां विशेषतः सर्वकारीयविद्यालयेषु संस्कृतशिक्षणस्य वार्तमानिकी स्थितिः कीदृशी अस्ति, अथ च छात्राणां संस्कृत अध्ययनस्य अभिरुचिः कथं वर्धते? सुष्ठु साम्प्रतिकश्चायं प्रश्नः कृतः अत्र भवता। दिल्ली विद्यालयेषु यद्यपि 6ठी कक्षातः 12शी कक्षापर्यन्तं संस्कृतशिक्षणस्य व्यवस्था अस्ति, एवं तथापि संस्कृतशिक्षकाणां नवीनशिक्षानीति 2020 इत्यनेन अत्याधिकाः अपेक्षाः सन्ति। एवं यतोहि तत्र व्यापकतया संस्कृतसंवर्धनस्य एवञ्च समुचित संस्कृतशिक्षणक्रियान्वयनस्य च संस्तुतयः सन्ति। सम्प्रति NCERT इति संस्था द्वारा नवीनपुस्तकानां क्रियान्वयनं जायमानोऽस्ति। तत्रापि अध्यापकेषु अत्यन्तः उत्साहः दृश्यते। छात्राः अपि संस्कृतपठने आत्मनः रुचिः प्रकटितं कुर्वन्ति। ते उत्साहेन श्लोकगायने, गीतगायने, संवादानां पठने, संस्कृतसम्भाषणे भागं गृह्णन्ति। संस्कृतस्य शिक्षकाः अपि युगधर्मानुकूलम् एवञ्च प्रभावी शिक्षणसम्प्रेषणेन सन्निहिताः भवन्ति। यथा कालिदासस्य उक्तिरपिरस्ति, श्लिष्टा क्रिया कस्यचिदात्मसंस्था संक्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधु शिक्षकाणां धुरिप्रतिष्ठा पैतव्य एव। अस्तु, शोभनं भवता अत्र प्रतिपादितं, परम् अहम् अत्र ज्ञातुमिच्छामि यथा दशम्याम् अथवा द्वादश्यां छात्राणाम् अन्यविषयाणां यादृशी संख्या भवति, तादृशी संख्या संस्कृते वर्तते अथवा न्यूना अस्ति, तद् किमपि तथ्यात्मकम् अत्र भवतु। यतोहि तत्र संस्कृतभाषा विकल्पात्मकः अस्ति, केवलं संस्कृतभाषा एव नास्ति। तत्र विकल्परूपेण वैदेशिकी भाषा यथा जर्मन्, फ्रेञ्च् इत्यादि भाषा वर्तते। इतोप्यन्यत् सम्प्रति AI अस्ति। एवं AI तर्हि आधुनिक युगधर्मानुकूलं छात्राणां तत्र रुचिः अधिकी भवति, अतः छात्राणां संख्या न्यूनायते। इतोपि अधिकं छात्राः ये भारतीयमूल्यैः सह सम्बद्धाः सन्ति, ते तु संस्कृतं स्वीकुर्वन्ति। एवम्, अस्तु, तर्हि तत्र अभिरुचिरेव मूलमस्ति। अस्तु महोदय, भवान् खलु विद्यालयीयः आचार्यः, एवम् अन्यत् अपि दायित्वं वहति, परम् अहं पश्यामि यत् प्राचीनसमये सामाजिकपरिवर्तने आचार्याणां शिक्षकाणां च महती भूमिका आसीत्। यथा आचार्यचाणक्यस्य सर्वत्र उल्लेखः भवति एव, किन्तु किं साम्प्रतिके काले तथा भवितुं कल्पयितुं वा शक्यते? आमूलचूलपरिवर्तनार्थं तथा आचार्याः शिक्षकाः कर्तुं किमपि शक्यन्ते? आम्, तदेवपि भवितुं शक्यते। यतोहि प्राचीनकालादेव शिक्षकः विद्योपादानस्य मुख्य अभिकल्परूपेण प्रतिष्ठितोऽस्ति। एवं शास्त्राणां ज्ञानाय प्रवर्तनाय च गुरूणाम् आश्रयः श्रेयस्करः भवति। उक्तं चापि शास्त्रेषु ध्यानमूलं गुरोः मूर्ति, पूजामूलं गुरोः पदं, मन्त्रमूलं गुरोर्वाक्यं, मोक्षमूलं गुरोः कृपा। शास्त्रेषु विविध शिक्षणकौशलसम्पन्नेषु गुरवः विश्वं महनीयाः कर्ण, अर्जुन, चन्द्रगुप्त सदृशाः उपादानाः अददत्। अध्यापकाः अपि सम्प्रति जागरूकाः सन्ति यत् तेषां छात्राणां व्यवहारे जीवनकौशलानि, अभिवृत्तयः, रुचयः, मूल्यानि, शारीरिकं मानसिकोन्नयनं सम्पृक्तः भवेत्। एवं सत्यमः भवान्। मान्य महोदय, भवता सम्भाषणार्थं नैजः समयः कल्पितः, एतदर्थं भवते भूयांशु धन्यवादः। धन्यवाद भवते कविवराय, आकाशवाणी दलाय, श्रोतृजनेभ्यः सन्तु मे शिवकामाः। नमो नमः। नमो नमः। रसिकाः श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीया सहयोगिनी सुषमा कुमारी।
एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति कामयामहे। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालय दरभंगा बिहार द्वारा एवं वेगन आउटरीच इत्यनयोः सह तत्त्वावधाने फूड प्लेनेट हेल्थ इति विषयम् आलक्ष्य एकं प्रामाणिक वेबिनार सम्मेलनम् आयोजितम्। सम्मेलनमिदं सितम्बर 16 सम्पन्नं जातम्। अत्र प्रोफेसर लक्ष्मी निवास पाण्डे विश्वविद्यालयस्य KST इत्यस्य कुलपतिनः गरिम्णः उपस्थितौ सम्पन्नमिदं सम्मेलनम् ICPR एवं कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य संयुक्त तत्त्वावधाने समायोजिता एकदिवसीय राष्ट्रिय संगोष्ठी विषयो अत्र अवर्तत नवाह्निक व्याकरण महाभाष्यकोशः इति। सरिसप्पाही मधुबनी बिहार कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य सम्बद्ध एकांशेन सितम्बर 15 नव्य न्याय पढ़ो विद्वान् बनो इति विषयम् आलक्ष्य एका विशिष्ट कार्यशाला समायोजिता। अयि संस्कृत समाराधकाः अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय च ऋचा झा प्रस्तौति एकां रुचिकरां कथाम्। आगच्छन्तु शृण्मः। अस्याः शीर्षको वर्तते समानमस्तु भोजनम्। बालकृष्णः गोकुले गोपालनं करोति स्म। प्रतिदिनं सः व्यस्यैः सह वनं गच्छति स्म। गोकुलस्थाः बालगोपालाः वासुदेवेन सह आसायं हिण्डन्ते स्म। मध्याह्ने ते सर्वे स्वगृहेभ्यः आनीतानि खाद्यवस्तूनि एकत्र उपविश्य खादन्ति स्म। एकस्मिन् दिने भोजनवेलायां सर्वे गोपाः कृष्णं परितः उपाविशन्। देवकीनन्दनः गोपबालान् अपृच्छत्, अद्य भोजनार्थं किमानीतम् इति। तदा प्रथमः अवदत्, मम समीपे दध्योदनं वर्तते। अपरः अभाषत, मम समीपे पृथुकाः। एवमेव सर्वे अपूपाः, लड्डुकाः, वटकाः, मोदकाः आनीताः इति अवदन्। तदा कृष्णः अवदत्, अयि मित्राणि, वयम् एतेषां खाद्यपदार्थानां मिश्रणं कुर्मः। सर्वे गोपालाः आनन्देन कृष्णाय स्वं स्वं खाद्यम् अयच्छन्। कृष्णः स्वयमेव पदार्थानां मिश्रणम् अकरोत्। सर्वेभ्यः च तद् मिश्रणं पर्यवेशयत्। तद् अपूर्वं स्वादिष्टं मिश्रणं सर्वेभ्यः अतीव अरोचत, यतः तस्मिन् मिश्रणे न केवलं खाद्यपदार्थाः अपि तु स्नेहश्च मिश्रितः। तदा गोपनायकः बालकृष्णः अवदत्, इतः परं वयं सर्वे सम्मिल्य एव भोजनं कुर्मः। अयि मित्राणि, अस्माकं मनांसि समानानि, विचाराः समानाः, भोजनमपि समानमस्तु इति। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतमिति। यस्मिन् प्रभागे नानाविधवाक्यानि ऐक्यभावयुतासु भाषासु प्रस्तूयते अस्माकं सहयोगिना जतिन शर्मणा। नवरात्रि पर्व माँ दुर्गा की उपासना का महान पर्व है। संस्कृत में नवरात्र पर्व दुर्गोपासनायाः महान पर्व वर्तते। मणिपुरी में नवरात्रि असि ईशोर दुर्गाभू खुरुमजबगी अचौबा कुम्मय्यमणि। नवरात्रि पर्व में 9 दिनों तक भक्त व्रत रखते हैं और पूजा करते हैं। संस्कृत में नवरात्र पर्वणि भक्ताः 9 दिनानि यावत् उपवासरताः भवन्ति, सहैव पूजाञ्च कुर्वन्ति। मणिपुरी में नुमित्मा पन्निदा लाइनिंगबा सिंगसरा आमा कातोक्तुन्ना ईशोर की पूजा पांथोगी। नवरात्र पर्व में घर घर में माँ के लिए दीपक जलाए जाते हैं। संस्कृत में नवरात्र पर्वणि गृहे गृहे मातुः कृते जनाः दीपानि प्रज्वालयन्ति। मणिपुरी में युमतुंग खुदिंगदा इमा महाकिदमत मैरा कतली। प्रियाः श्रोतारः, आगता गमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मेलिष्यामः इति अस्ति मे वचनम्। भवन्तः सर्वे स्वकीय जिज्ञासां प्रतिपुष्टिप्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।